श्री पद्मावती नवरत्नमालिका। श्रीमान् यस्या प्रियः सन् सकलमपि जगज्जङ्गमस्तावराद्यम् स्वर्भूपातालभेदम् विविधविधमहाशिल्पसामर्थ्यसिद्धम् रञ्जन् ब्रह्मामरेन्द्रैः त्रिभुवनजनक स्तूयते भूरिशो यः सा विष्णोर्येकपत्नी त्रिभुवनजननी पातु पद्मावती नः। श्रीमान् यस्या प्रियः सन् सकलमपि जगज्जङ्गमस्तावराद्यम् स्वर्गोपातालभेदम् विविधविधमहाशिल्पसामर्थ्यसिद्धम् रञ्जन् ब्रह्मामरेन्द्रैः त्रिभुवनजनक स्तूयते भूरिशो यः सा विष्णोर्येकपत्नी त्रिभुवनजननी पातु पद्मावती नः। श्रीशृङ्गारैकदेवीं विधिमुखसुमन कोटिकोटिरजाग्रत् रत्नज्योत्स्ना प्रसार प्रकटित शरणाम्बोजनीराजितार्चाम् गीर्वाणस्त्रैनवाणि परिपणितमहाकीर्ति सौभाग्यभाग्याम् केलानिर्दग्धदैन्य श्रमविषममहारण्यघन्याम् नमामि। विद्युत्कोटिप्रकाशाम् विविधमणिधनोन्निद्रसुस्निग्धशोभा सम्पत्सम्पूर्णहारात् यभिनव विभवालङ्क्रियोल्लासिकण्ठाम् आद्याम् विद्योतमान स्मितरुचिरचितानल्पचन्द्रप्रकाशाम् पद्माम् पद्मायताक्षीम् पदनलिननमत्पद्मसद्माम् नमामि। शश्वत्तस्याश्रयेऽहम् चरणसरसिजम् शार्ङ्गपाणि पुरन्द्र्याः स्तोकम् यस्या प्रसाद प्रसरति मनुजे क्रूरदारिद्र्यदग्धे सोऽयम् सद्यो नवद्य स्थिरतररुचिरश्रेष्ठभूयिष्ठनव्य स्तव्यप्रासादपङ्क्ति प्रसिद्ध बहुविध प्राभवो भो भवीति सौन्दर्योत्पेलहेमाम्बुज महितमहासिंहपीताश्रयाट्याम् पुष्यन्नीलारविन्द प्रतिमवरकृपापूरसम्पूर्णनेत्राम् ज्योत्स्ना पीयूषधारा वहनवसुषम क्षौमधामोज्ज्वलाङ्गीम् वन्दे सिद्धेश चेतस् सरसिजनिलयाम् चक्रिसौभाग्यरुद्धिम् संसारक्लेशहन्त्रीम् स्मितरुचिरमुखीम् सारशृङ्गारशोभाम् सर्वैश्वर्यप्रदाद्रीम् सरसिजनयनाम् संस्तुताम् साधुवृन्दैः संसिद्धस्निग्धभावाम् सुरहितचरिताम् सिन्धुराजात्मभूताम् सेवे सम्भावनीयानुपमितमहिमाम् सच्चिदानन्दरूपाम् सिद्धस्वर्णोपमान द्युसिलसिततनुम् स्निग्धसम्पूर्णचन्द्र व्रीडासम्पाधिवक्त्राम् तिलसुमविजयोद्योगनिर्नित्रनासाम् तादात्मोत्फुल्ल नीलाम्बुज हसनचनात्मीय सक्षुप्रकाशाम् बालश्रीलप्रवाल प्रियसखचरण द्वन्द्वरम्याम् भजेऽहम् याम् देवीम् मौनिवर्या शयत् अमरवधू मौलिमाल्यार्चिताङ्ग्रीम् संसारासारवाराणिधिधरधरणि सर्वदा भावयन्ते
श्रीकारोत्तुङ्गरत्न प्रचुरित कनक स्निग्ध शुद्धान्तलीलाम् तां सश्वत्पादपद्म श्रयत अखिल कृता क्लादिनीं क्लाधयेऽहम् आकाशाधीशपुत्रीं श्रुतजननि वहादीनचेत प्रवृत्तिम् वन्दे श्रीवेङ्कटेश प्रभुपरमहिषीं दीनचित्तप्रतोषाम् पुष्यत्पादारविन्द प्रसृमरसुमः शामित स्वाश्रितान्तः तामिस्रां तत्त्वरूपां सुखपुरनिलयां सर्वसौभाग्यधात्रीम् आकाशाधीशपुत्रीं श्रुतजननि वहादीनचेत प्रवृत्तिम् वन्दे श्रीवेङ्कटेश प्रभुपरमहिषीं दीनचित्तप्रतोषाम् पुष्यत्पादारविन्द प्रसृमरसुमः शामित स्वाश्रितान्तः तामिस्रं तत्त्वरूपां सुखपुरनिलयां सर्वसौभाग्यधात्रीम् श्रीशेषशर्माभिनवोपक्लिप्ता प्रियेण भक्त्या च समर्पितेयम् पद्मावती मङ्गलकण्ठभूषा विराजतां श्रीनवरत्नमाला श्रीशेषशर्माभिनवोपक्लिप्ता प्रियेण भक्त्या च समर्पितेयम् पद्मावती मङ्गलकण्ठभूषा विराजतां श्रीनवरत्नमाला। इति श्री पद्मावती नवरत्नमालिका स्तुति समाप्ता। सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द। श्रीं श्रियै नमः।